ब्रह्मणस्पतिर्ब्रह्मपूता पुनातु माम्। यदुच्छिष्टमभोज्यं यद्वा दुश्चरितं मम सर्वं पुनन्तु मामापो सतां च प्रतिग्रहः स्वाहा। अग्निश्च पावन्युश्च मन्युपदयश्च मन्यकृतेभ्यः पापेभ्यो रक्षन्ताम्। यदह्ना पापमकारुषम् मनसा वाचा हस्ताभ्याम् पद्भ्यामुदरेण शिष्णा अहस्तदवलुम्बत। यत्किञ्च दुरितं मयि इदमहं माममृतयोनो सत्ये ज्योतिषि जुहोमि स्वाहा। सूर्यश्च पावन्युश्च मन्युपदयश्च मन्यकृतेभ्यः पापेभ्यो रक्षन्ताम्। यद्रात्र्या पापमकारुषम् मनसा वाचा हस्ताभ्याम् पद्भ्यामुदरेण शिष्णा रात्रिस्तदवलुम्बत। यत्किञ्च दुरितं मयि इदमहं माममृतयोनो सूर्ये।